श्री परमात्मने नमः। यथार्थ गीता श्रीमद्भगवद्गीता अथ षोडशोऽध्यायः। योगेश्वरस्य भगवतः श्रीकृष्णस्य प्रश्नानां प्रस्तुतीकरणस्य स्वकीया एका विशिष्टा शैली वर्तते। पूर्वं तु ते प्रकरणस्य विशेषतायाः उल्लेखं कुर्वन्ति, येन पुरुषः प्रश्नाभिमुखं भवेत् आकर्षितः। तदनन्तरं स तत्प्रकरणं सुस्पष्टयति। उदाहरणार्थं कर्मविषये चिन्तनीयम्। स द्वितीयाध्याये प्रेरणाम् अददात् यद् अर्जुन कर्म कुरु। तृतीयाध्याये तेन संकेतितं यत् निर्धारितं कर्म कुरु। निर्धारितं कर्म किमस्ति? तदोक्तं यज्ञस्य प्रक्रियैव कर्म अस्ति। पुनस्तेन यज्ञस्य स्वरूपम् अनुक्त्वा पूर्वं यज्ञः कुतः आयातः, ददाति च किम् इति वर्णितम्। चतुर्थाध्याये 13-14 विधिभिः यज्ञस्य स्वरूपं स्पष्टं कृतम्। यस्य विधानं कर्म समुच्यते। अत्र कर्म स्पष्टं भवति यस्य शुद्धार्थः अस्ति योगः, चिन्तनम्, आराधना, यो समनसेन्द्रियाणां च क्रियया सम्पन्नः भवति। अनेनैव प्रकारेण तेन नवमाध्याये दैवासुरी च सम्पदः नाम गृहीतम्। उभयोः सम्पदोपरि बलं ददौ यद् अर्जुन आसुरीस्वभावयुक्ताः मां तुच्छं मत्वा सम्बोधयन्ति, अहमपि मानवशरीरमेव आधारीकृत्य विराजे। कुतो हि इयं स्थितिः मह्यं मानवशरीरे एव समुपलब्धा। किन्तु आसुरी स्वभाववन्तः मूढस्वभाववन्तश्च मां नोपासते। यदा तु दैवी सम्पद्युक्ताः भक्तजनाः अनन्यश्रद्धया माम् उपासते। किन्तु एतासां सम्पदां स्वरूपं गठनं च इदानीं यावत् न वर्णितं तेन। इदानीं षोडशाध्याये योगेश्वरः तासां स्वरूपं सुस्पष्टयितुं संलग्नो भवति। यासु प्रथमं दैवीसम्पदः लक्षणानि सन्ति प्रस्तुतानि। श्रीभगवानुवाच। अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्। भयस्य सर्वथा भावः, अन्तःकरणस्य शुद्धता, तत्त्वज्ञानार्थं ध्याने दृढा स्थितिः अथवा अचलध्यानं, सर्वस्वस्य समर्पणम्, इन्द्रियाणां सम्यक् प्रकारेण दमनं, यज्ञस्य आचरणम् अर्थात् यथा श्रीकृष्णेन चतुर्थाध्याये स्वयं विवेचितं संयमाग्नौ हवनम्, इन्द्रियाग्नौ हवनम्, प्राणापानयोः हवनम्, अन्ते ज्ञानाग्नौ हवनम् अर्थात् आराधनायाः प्रक्रिया, या केवलं मनसः इन्द्रियाणां च आन्तर्क्रियया सम्पद्यते। तिलयववेदादिभिः सामग्रीभिः सम्पद्यमानस्य यज्ञस्य गीतोक्तयज्ञेन नास्ति कोऽपि सम्बन्धः। श्रीकृष्णः एतादृशं किमपि कर्मकाण्डं यज्ञं न मेने। स्वाध्यायः अर्थात् स्वरूपाभिमुखम् अग्रेसरकारकम् अध्ययनम्। तपः
अर्थात मनसा सहितम इंद्रियगणम इष्टानुरूपम वर्तनम तथा आर्जवम शरीरेन्द्रिय सहितांतःकरणस्य सरलता। अहिंसा सत्यमक्रोधस् त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम्। अहिंसा अर्थात आत्मोद्धारः नाम आत्मानम् अधोगतौ प्रापणमेव हिंसा कथ्यते। श्रीकृष्णः ब्रवीति यद्यहं ससावधानं कर्म न करवाणि तदास्याः सम्पूर्णायाः प्रजायाः हननकर्ता वर्णसंकरस्य च निर्माता भवामि। आत्मनः शुद्धः वर्णः अस्ति परमात्मा। तस्य आत्मनः प्रकृतौ भ्रमणं वर्णसंकरः कथ्यते। आत्मनः प्रकृतौ भ्रमणम् एव हिंसा तथा आत्मोद्धार एव अहिंसास्ति। सत्यम् अर्थात् सत्यस्य अर्थः यथार्थप्रियभाषणञ्च नास्ति। भवान् कथयति इदं वस्त्रं मामकम् अस्ति, तर्हि किं भवान् सत्यं वदति? इतोऽधिकम् अलीकं किमपरं भविष्यति? यदा शरीरमेव भवतः नास्ति, नश्वरमस्ति, तदा अस्य आवरकं वस्त्रं कथं भवतः? वस्तुतः सत्यस्य स्वरूपं योगेश्वरः स्वयं वर्णितवान् यत् अर्जुन सत्यवस्तुनः कालत्रयेऽपि कदापि भवति न अभावः। अयम् आत्मैव सत्यमस्ति, परमं सत्यमस्ति। अस्मिन् सत्ये दृष्टिं सन्धानय। क्रोधस्य अनाविर्भावः, सर्वस्वस्य समर्पणं, शुभाशुभकर्मफलानां त्यागः, चित्तस्य चञ्चलतायाः सर्वथा अभावः, लक्ष्यस्य प्रतिकूलं निन्दितकार्यस्य अविधानं, सम्पूर्णप्राणिषु दयाभावः, इन्द्रियाणां विषयेषु जाते संयोगेऽपि तेषु आसक्तेः अभावः, कोमलता, स्वलक्ष्यात् विमुखे सति लज्जा, व्यर्थचेष्टानां सर्वथा अभावः, तथा तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत। तेजः नाम यद् एकमात्रेश्वरे चकास्ति तस्य तेजसा जगतः कार्यं चलति। महात्मनः बुद्धस्य दृष्टिपातानन्तरम् एव अंगुलिमालस्य विचारे जातं परिवर्तनम्। एतत् तत् तेजसः एव आसीत् परिणामः। येन तेजसा कल्याणं सृज्यते यद् आसीत् महात्मनि बुद्धे। अपि च क्षमा, धैर्यं, शुद्धिः, कस्मिन् अपि शत्रुभावाभावः, स्वस्मिन् पूज्यताभावस्य सर्वथा अभावः। अर्जुन, एतद् यद् उक्तं लक्षणं तद् दैवीसम्पदं प्राप्तस्य पुरुषस्य अस्ति। अनेन प्रकारेण 26 लक्षणानि वर्णितानि, यानि सर्वाणि साधनायां परिपक्वावस्थायुते पुरुषे मिलन्ति। आंशिकरूपतश्च भवत्यपि सुनिश्चितानि। आसुरीसम्पदा प्लावितस्य मनुष्यस्य अपि इमे गुणाः वर्तन्ते, किन्तु प्रसुप्ताः भवन्ति। तस्मादेव जघन्यपापाचारिणः कृतेऽपि
कल्याणस्य अधिकारः वर्तते। इदानीम् आसुरीसम्पदः प्रमुखानि लक्षणानि प्रवदति श्रीकृष्णः। दम्भोदर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरी। पार्थ, पाखण्डः, गर्वः, अभिमानः, क्रोधः, कटुवचनम्, अज्ञानञ्च इमानि पूर्वोक्तानि लक्षणानि आसुरीसम्पदायुक्तस्य पुरुषस्य सन्ति। उभयोः सम्पदोः कार्यं किमस्ति? दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता मा शुचः सम्पदं दैवी अभिजातोऽसि पाण्डव। उक्तोभयोः सम्पदोः दैवी सम्पत्तु विमोक्षाय अर्थात् विशेषमोक्षार्थम् अस्ति। आसुरी सम्पच्च बन्धनाय मान्यतां प्राप्तवती। अर्जुन, त्वं मा शुचः, कुतो हि त्वं प्राप्तदैवी सम्पद् असि। विशेषां मुक्तिं प्राप्स्यसि अर्थात् मां प्राप्स्यसि। ताः सम्पदः क्व तिष्ठन्ति? द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्त आसुरं पार्थ मे शृणु। अर्जुन, अस्मिन् संसारे जीवानां स्वभावः द्विविधः भवति। देवानामिव तथा असुराणामिव। यदा हृदये दैवी सम्पत् कार्यरूपं धारयति तदा मानवः देवता समुच्यते। यदा आसुरी सम्पदः भवति बाहुल्यं तदा मनुष्यः असुरायते। सृष्टौ इमे द्वे जाति विद्येते। उक्तजातिद्वयान्तर्गतः मानवः कामम् अरबदेशे प्रादुर्भूतो भवेत्, कुद्वा ऑस्ट्रेलियायां कुत्रापि गृहीतजन्मा भवेत्। वस्तुतः जातिद्वयान्तर्गतमेव तस्य जन्म। इदानीं यावत् देवानां स्वभावः सविस्तरं वर्णितः, सम्प्रति असुराणां स्वभावं मत्तः विस्तारपूर्वकम् आकर्णय। प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते। अर्जुन, असुरगणाः कार्यं कर्म प्रवर्तितुं तथा अकर्तव्यकार्यात् निर्वर्तितुमपि न जानन्ति। अतएव तेषु न वर्तते शुद्धता न च आचरणं, न सत्यं समुपलभ्यते। तेषां पुरुषाणां विचाराः कीदृशाः भवन्ति? असत्यमप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहेतुकम्। आसुरी प्रकृतिशीलाः ते मनुष्याः कथयन्ति यत् जगदाश्रयरहितमस्ति, सर्वथा अलीकमस्ति, ईश्वरं विना च स्वयमेव स्त्रीपुरुषयोः संयोगात् उत्पन्नमस्ति। अतएव
केवलं भोगानां भोगाय एव अस्ति इदं जगत्। अतो व्यतिरिक्तम् अपरं किमस्ति? एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः। अस्य मिथ्यादृष्टिकोणस्य अवलम्बेन येषां स्वभावः प्रनष्टः जातः वर्तते ते मन्दबुद्धयः, अपकारिणः, क्रूरकर्माणः मनुष्याः केवलं जगतः विनाशाय एव उत्पद्यन्ते। काममाश्रित्य दुष्पूरम् दम्भमानमदान्विताः मोहाद्गृहीत्वात् सद्ग्राहान् प्रवर्तन्ते शुचिव्रताः। ते मनुष्याः दम्भमानमदादियुक्ताः सन्तः केनापि प्रकारेण न पूरयितुमर्हाणां कामनानाम् आश्रयं गृहीत्वा ज्ञानेन मिथ्यासिद्धान्तान् गृहीत्वा अशुभ तथा भ्रष्टव्रतादिभिः युक्ताः भवन्तः संसारे प्रवर्तन्ते। ते व्रतमपि कुर्वन्ति किन्तु सन्ति पथभ्रष्टाः। चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमा एतावदिति निश्चिताः। ते अन्तिमश्वासं यावत् नानाचिन्तां धारयन्तः जीवन्ति। विषयाणाम् उपभोगे तत्परास्ते अलमेतावद् आनन्दः इति मन्यन्ते। तेषां मान्यता भवति यत् यावत् भवेत् सम्भवः भोगस्य सङ्ग्रहश्चयनीयः, नातः परं किमप्यस्ति। आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान्। आशारूपीषु शताधिकशूलीषु तत्र सन्ति निबद्धाः। अर्थात् एकया शूल्या जनाः म्रियन्ते, अत्र तु ते शताधिकशूल्यः। कामक्रोधे परायणाः विषयभोगानां पूर्तये ते अन्यायपूर्वकं धनादिकं बहुपदार्थजातं चेतुं चेष्टां कुर्वन्ति। अतः धनार्जनाय ते रात्रिन्दिवसम् असामाजिकं पदम् उत्थापयन्ति। अग्रे कथयति, इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम्। ते विचारयन्ति यन्मया अद्येतद् उपलब्धम् अमुं मनोरथं प्राप्स्यामि। मम सविधे एतावत् धनमस्ति, पुनः कदाचित् यद्धनं भविष्यति। असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्ध
सिद्धोऽहं बलवान् सुखी। सः शत्रुः मया व्यापादितः अपरानपि शत्रून् व्यापादयिष्यामि। अहम् एव ईश्वरस्य ऐश्वर्यस्य च भोक्तास्मि। अहं सिद्धियुक्तः बलवान् सुखी चास्मि। आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया। यक्ष्ये दास्यामि मोदिष्य इत्यज्ञानविमोहिताः। अहं महाधनी महाकुटुम्बवान् अस्मि। मम सदृशः न कोऽप्यपरः। अहं यज्ञं करिष्यामि, दानं दास्यामि, हर्षं लप्स्ये। एतत्प्रकारकाज्ञानेन ते विमोहिताः भवन्ति। किं यज्ञः दानञ्च अपि अज्ञानमस्ति? अत उपरि 17तमे श्लोके स्पष्टं कृतमस्ति। एवं जातेऽपि ते न हि विरमन्ति। प्रत्युत अनेकभ्रान्तीनां ते स्वयं मृगया भवन्ति। अत उपरि कथयति अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च। नानाप्रकारेण भ्रान्तचित्ताः मोहजाले निबद्धाः विषयभोगेषु अत्यन्तम् आसक्ताः ते दुष्टासुरीस्वभावयुक्ताः मनुष्याः अपवित्रनरके पतन्ति। अग्रे चलित्वा कृष्णः स्वयं वक्ष्यति किमस्ति नरकः। आत्मसम्भाविताः स्तब्धा धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम्। आत्मानं श्रेष्ठं मन्यमानाः धनमानमदयुक्ता भूत्वा ते सगर्वाः मनुष्याः शास्त्रविधिरहितं केवलं नाममात्रैः यज्ञैः सपाखण्डं यजनं कुर्वन्ति। किं तदेव यज्ञं कुर्वन्ति यथा कृष्णेनोक्तम्? न हि तं विधिं परित्यज्य यजन्ते। कुतो हि विधिः योगेश्वरेण स्वयं वर्णितः। चतुर्थे अध्याये 24 श्लोकतः 33तमे श्लोके तथैव षष्ठाध्याये 10 श्लोकतः 17 श्लोकपर्यन्तं तेन स्पष्टीकृतमस्ति। अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः। ते परनिन्दाकर्तारः अहङ्कारे बले गर्वे कामनायां क्रोधे च परायणाः पुरुषाः स्वस्य परस्य च शरीरे स्थितं माम् अन्तर्यामिनं परमात्मानं द्वेषबुद्ध्या पश्यन्ति। शास्त्रविधिना परमात्मनः स्मरणम् अस्ति एकः यज्ञः। ते इमं विधिं विहाय नाममात्रस्य यज्ञं कुर्वन्ति। यज्ञस्य नाम्ना
न किंचित किंचित कुर्वन्तः सन्तः ते स्वस्मिन् शरीरे तथा परस्य शरीरे स्थितं मां परमात्मानं निन्दन्ति। ते जनाः द्वेषं कुर्वन्ति, सुरक्षिताश्च भवन्ति। किम् एते अपि भविष्यन्ति सुरक्षिताः? अत उपरि कथयति नहि। तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमशुभान् आसुरीष्वेव योनिषु। मत्तः द्वेषकर्तॄन् पापाचारिणः क्रूरकर्माणः नराधमान् अहं संसारे निरन्तरम् आसुरीयोनिषु पातयामि। ये शास्त्रविधिं परित्यज्य यजन्ते ते पापयोनयः मनुष्येषु अधमाः कथ्यन्ते। इमे क्रूरकर्माणः कथिताः सन्ति, न अन्ये केऽपि सन्ति अधमाः। पूर्वमुक्तमासीत् एतादृशान् अधमान् अहं नरके पातयामि। तदेव अत्र कथयति यत् तान् अजस्रमासुरीयोनिषु पातयामि। एष एव नरकः अस्ति। साधारणकारागारयातनापि भवति भयङ्करी। इह अनवरतमासुरीयोनिषु पतनस्य क्रमः कियान् दुःखदोऽस्ति। अतः दैवीसम्पदि प्रयत्नशीलेन भवितव्यम्। आसुरीं योनिमापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम्। कौन्तेय, मूर्खाः मनुष्याः जन्मजन्मान्तरं यावत् आसुरीं योनिं प्राप्ताः सन्तः मां न लब्ध्वा पूर्वतः अपि अतिनीचां गतिं लभन्ते। तस्यास्ति नाम नरकः। पश्यन्तु कुतः नरकस्य आविर्भावः। त्रिविधं नरकस्येदम् द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत्त्रयं त्यजेत्। कामक्रोधलोभाश्च त्रयः इमे नरकस्य मूलद्वाराणि सन्ति। इमे आत्मनः नाशकाः सन्ति, ताम् अधोगतिं प्रापकाः सन्ति। अतः एतेषां त्रयाणां त्यागः कर्तव्यः। एतेषां त्रयाणाम् उपरि आसुरी सम्पत् स्थिता वर्तते। एतत्त्यागेन अपि लाभः। एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम्। कौन्तेय, नरकस्य एतद्द्वारत्रयेण मुक्तः पुरुषः एव परमकल्याणाय आचरणं कर्तुं सक्षमो भवति। येन सः परमगतिम् अर्थात् मां लभते। एतेषां कामादिविकारत्रयाणां त्यागे सत्येव मनुष्यः नियतं कर्म करोति, यस्य परिणामः परमश्रेयोऽस्ति। यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति
न सुखं न परां गतिम्। यः पुरुषः उपर्युक्त शास्त्र विधिं विहाय अर्थात् तच्छास्त्रं न किमपि अन्यं शास्त्रम् इति गुह्यतमं शास्त्र यत् 15तः 20 पर्यन्तं गीता स्वयं पूर्णशास्त्रम् अस्ति, यत् शास्त्रं श्रीकृष्णेन स्वयमेव प्रत्यपादि, तं विधिं विहाय यः स्वेच्छया व्यवहरति न स सिद्धिं लभते न च परमगतिं सुखञ्च। तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि। अतएवार्जुन त्वदर्थम् अनयोः कर्तव्याकर्तव्ययोः व्यवस्थायाम् अहं किं करवाणि किञ्च न करवाणि, अस्यां व्यवस्थायां शास्त्रम् एवैकं प्रमाणमस्ति। एवं ज्ञात्वा शास्त्रविधिप्रतिपादितं नियतकर्म एव त्वया कर्तुं योग्यमस्ति। तृतीयाध्यायेऽपि योगेश्वरः श्रीकृष्णः नियतं कर्म कुरु इति नियतकर्मोपरि बलं दत्तवान्, उक्तवान् च यज्ञस्य प्रक्रियैव तन्नियतं कर्म अस्ति। तच्च यज्ञाराधनायाः विधिविशेषस्य चित्रणमस्ति, यं मनसः सर्वथा निरोधं कृत्वा शाश्वते ब्रह्मणि प्रवेशं दापयति। अत्रोक्तं तेन यत् कामक्रोधलोभाश्च नरकस्य 3 प्रमुखद्वाराणि सन्ति। एतेषां त्रयाणां त्यागे सति तत्कर्मणः नाम नियतकर्मणः आरम्भो भवति, यस्य वर्णनं भूयो भूयो मया कृतं, यत् परमश्रेयसः परमकल्याणस्य च प्रदायकम् आचरणम् अस्ति। बहिः सांसारिककार्येषु यो यावान् व्यस्तोऽस्ति तावानेवाधिकाः कामक्रोधलोभाश्च तस्य पार्श्वे सुसज्जिताः विराजन्ते। कर्म कीदृशमेवं वस्तु अस्ति यत् कामक्रोधानां त्यागोत्तरम् एव तस्मिन् प्रवेशो मिलति। कर्मणः तदाचरणे जायते सन्निवेशः। यः शास्त्रविधिं परित्यज्य स्वेच्छयाचरणं करोति तस्य कृते सुखसिद्धिः परमगतिश्च न सुलभा। इदानीं कर्तव्याकर्तव्ययोः व्यवस्थायां शास्त्रम् एव एकमात्रप्रमाणमस्ति। अतः शास्त्रविध्यनुसारेण कर्माचरणं त्वदर्थं समीचीनमस्ति। तच्छास्त्रं गीता एव अस्ति। निष्कर्षः: अस्य अध्यायस्य प्रारम्भे योगेश्वरेण श्रीकृष्णेन सविस्तरं दैवीसम्पदः वर्णनं कृतं, यस्यां ध्याने सुस्थितिः, सर्वस्वस्य समर्पणम्, अन्तःकरणस्य शुद्धिः, इन्द्रियाणां दमनं, मनसः शमनं, स्वरूपस्य स्मरणदायकम् अध्ययनं, यज्ञार्थं प्रयत्नः, मनसा सहितमिन्द्रियाणां तापनम्, अक्रोधः, चित्तस्य शान्तौ प्रवाहितभवनम् इत्यादि 26 लक्षणानि उक्तानि। यानि लक्षणानि इष्टस्यान्तिकं प्राप्तौ योगसाधनायां प्रवृत्ते कस्मिन् साधके सम्भवानि सन्ति, आंशिकरूपेण सर्वेषु वर्तन्ते। तदनन्तरं
तेन आसुरी सम्पदः प्रधानरूपेण पञ्चशा विकाराणां नाम वर्णितम्, यथा अभिमानः, दम्भः, कठोरता, अज्ञानं, कटुभाषणम् इत्यादि। अन्ते च निर्णयम् अदात् यत् अर्जुन, दैवीसम्पदस्तु विमोक्षाय पूर्णरूपेण निवृत्त्यर्थं सन्ति परमपदस्य प्राप्तेः कारणानि, आसुरीसम्पदश्च बन्धनार्थम् अधोगतिप्रदानाय च सन्ति। अर्जुन, शोकं मा विधेहि, कुतो हि त्वं प्राप्तदैवीसम्पदः असि। इमाः सम्पदः क्व भवन्ति? तेनोक्तम्, अस्मिन् संसारे मनुष्याणां स्वभावः द्विविधः भवति, देवानामिव असुराणाम् इव च। यदा दैवीसम्पदः बाहुल्यं भवति तदा मनुष्यः देववज्जायते, यदा चासुरीसम्पदः बाहुल्यं भवति तदा मनुष्यः असुरवज्जायते। सृष्टौ केवलं मनुष्याणाम् एव जातियुगलम्। कामं स कुत्रापि प्रादुर्भवेत्, किमपि सम्बोधनं प्राप्नुयात्, तदनन्तरं तेन आसुरीस्वभाववतां मनुष्याणां लक्षणं सविस्तरं वर्णितम्। आसुरीसम्पद्वान् पुरुषः कर्तव्यकर्मणि प्रवर्तितुं जानाति एव न हि, अकर्तव्यकर्मणो निवर्तितुमपि न जानाति। यदा असौ कर्मणि प्रवृत्तः एव न अभवत् तदा तु तस्मिन् न सत्यं भवति, न शुद्धिः, न च आचरणम्। तस्य विचारे जगन्निराश्रयम् ईश्वरं विनापि स्वयं स्त्रीपुरुषयोः संयोगात् समुत्पन्नं बभूव इति। अतः केवलं भोगभोगाय जगदिदम्, अतः परं किमस्ति? अयं विचारः कृष्णस्यापि काले चलति स्म, पूर्वमपि आसीत्। केवलं चार्वाकेन एव विचारः अयं प्रचारितः नैतत् तथ्यम्। यावत् जनमानसे दैव्याः आसुर्याश्च सम्पदः पतनोत्थानमस्ति तावत् स्थास्यति। श्रीकृष्णः वदति, ते मन्दबुद्धयः क्रूरकर्माणः पुरुषाः सर्वेषाम् अहिताय कल्याणस्य नाशाय च संसारे प्रादुर्भवन्ति। ते कथयन्ति, मम द्वारेण शत्रुः अयं हतः, अपरञ्च हनिष्यामि। अनेन प्रकारेण अर्जुन, कामक्रोधवशीभूताः ते पुरुषाः शत्रून् न घ्नन्ति, प्रत्युत स्वशरीरे तथा परस्य शरीरे स्थितं मां परमात्मानं प्रति द्रोहं कुर्वन्ति। तर्हि किम् अर्जुनः प्रणं कृत्वा जयद्रथादीन् हतवान्? यदि हन्ति तर्हि आसुरीसम्पद्युक्तः अर्जुनः परमात्मना सह द्वेषकर्ता अस्ति। यदा तु अर्जुनं सुस्पष्टम् उक्तवान् श्रीकृष्णः, त्वं दैवीसम्पदं प्राप्तवान् असि, चिन्तां मा कुरु। अत्रापि स्पष्टम् अभवत् यत् ईश्वरस्य निवासः सर्वेषां हृदयदेशे वर्तते। स्मरणीयमेतत् यत् त्वां कश्चित् सततं निरीक्षमाणः विराजते। अतः सदैव शास्त्रनिर्दिष्टायाः क्रियायाः कर्तव्यम् आचरणम्, अन्यथा दण्डः प्रस्तुतोऽस्ति। योगेश्वरेण श्रीकृष्णेन पुनः उदीरितं यत् आसुरीसम्पद्युताः क्रूराः मनुष्याः मया भूयो भूयो नरके पात्यन्ते। नरकस्य स्वरूपं किमस्ति? तदोक्तवान्, भूयो भूयः नीचाधमयोनिषु पतनं परस्परं पर्यायौ स्तः। एतदेव नरकस्य स्वरूपम्।
कामक्रोधलोभाश्च नरकस्य 3 प्रमुखद्वाराणि सन्ति। एतेषु द्वारत्रयेषु आसुरीसम्पदः सन्ति समाश्रिताः। एतेषां त्रयाणां त्यागोत्तरं तस्य कर्मणः आरम्भो भवति यस्य मया वारं वारं चर्चा कृता। सिद्धम् अभवत् यत् कर्मेतादृशं किमपि वस्तु अस्ति यस्य आरम्भः कामक्रोधलोभानाञ्च त्यागानन्तरम् एव भवति। सांसारिककार्येषु समर्यादं सामाजिकव्यवस्था निर्वाहस्य चिन्तने ये सन्ति व्यस्ताः, कामक्रोधलोभादयः तेषां समीपम् अतिसुसज्जिताः समायान्ति। वस्तुतः एतेषां त्यागेन परमात्मनि प्रवेशदायके निर्धारितकर्मणि प्रवेशो मिलति। अतः अहं किं करोमि किं न करोमि एतत् कर्तव्याकर्तव्ययोः शास्त्रमेव प्रमाणम् अस्ति। तच्च शास्त्रं किम्? इयमेव गीताशास्त्रम्। किमन्यैः शास्त्रविस्तरैः? अतएव एतत् शास्त्रनिर्धारितं कर्म नाम विशेषम् अर्थात् यथार्थं कर्म त्वं विधेहि। अस्मिन् अध्याये योगेश्वरेण श्रीकृष्णेन दैव्यासुरीसम्पदोः सविस्तरं वर्णनं विहितम्। तयोः स्थानं मानवस्य हृदयम् इति आदिदेश, तस्य च फलम् अब्रवीत्। अतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम 16ओऽध्यायः। इति श्रीमत्परमहंसपरमानन्दशिष्यस्वामी अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्ये दैवासुरसम्पद्विभागयोगो नाम 16ओऽध्यायः। हरिः ॐ तत्सत्।